मुनित्रयं नमस्कृत्य तदुक्तेः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। अस्माभिः एकदेशसमासः दृश्यमानः वर्तते। तत्र अर्धन्नपुंसकम् इति सूत्रे दलकृत्यं द्रष्टव्यमासीत्। अर्धन्नपुंसके समांशवाचे अर्धशब्दः नित्यं क्लीबे सः प्राग्वत् अर्धपिप्पली पिप्पल्याः अर्धम् अर्धपिप्पली इति उदाहरणम् अस्माभिः दृष्टं। तत्र क्लीबे किम् इति वर्तते। अर्धन्नपुंसकम् इति सूत्रे अर्धम् इति पदं मास्तु, यतोहि अर्धशब्दः नपुंसकलिङ्गे एव वर्तते सर्वदा इति प्रष्टुः आशयः। क्लीबे नपुंसके इति मास्तु इति। अर्धम् इति शब्दः सर्वदा नपुंसकलिङ्गे एव अस्ति, अतः नपुंसके इति मास्तु इति। तथा चेत् ग्रामार्धः, ग्रामस्य अर्धः इति विग्रहे अर्धम् इति सुबन्तेन षष्ट्यन्तेन सुबन्तेन सह समस्यते। ग्रामार्धः इत्यत्रापि एकदेशीयसमासः स्यात्। तथा सति अर्धग्रामः इति प्रयोगः प्राप्नोति। तन्मा भवतु। नपुंसकलिङ्गे विद्यमानस्यैव शब्दस्य एकदेशीयसमासः भवतु इत्येतदर्थम् अत्र नपुंसके इति सूत्रे उक्तमस्ति। अतः ग्रामार्धः इत्यत्र अर्धग्रामः इति प्रयोगः न भवति। द्रव्यैक्ये एव एकदेशिना अर्धं पिप्पलीनाम् इति वर्तते। पिप्पलीनाम् अर्धम् इति अत्र एकदेशी नास्ति इति कृत्वा समासः न भवति। अग्रे सूत्रं द्वितीय तृतीय चतुर्थ तुर्याण्यन्यतरस्याम् इति। द्वितीय तृतीय चतुर्थ तुर्याणि, तुयाणि इति जातं, तुर्याणि अन्यतरस्याम् इति द्विपदं सूत्रं। द्वितीय तृतीय चतुर्थ तुर्याणि इति प्रथमा विभक्ति बहुवचनम्, अत्र एकवचनम् इति अस्ति। द्वितीय तृतीय चतुर्थ तुर्याणि इति प्रथमा विभक्ति बहुवचनम्। अन्यतरस्याम् इति विभक्तिप्रतिरूपकम् अव्ययम्। द्वितीयश्च तृतीयश्च चतुर्थश्च तुर्यश्च इति द्वितीय तृतीय चतुर्थ तुर्याणि चार्थे द्वन्द्वः इति सूत्रेण इतरेतर योगद्वन्द्वः समासः अत्र वर्तते। विभाषा इति सूत्रम् अनुवर्तते। तत्पुरुषः इति सूत्रम् अधिक्रियते। समर्थः पदविधिः इति सूत्रम् अधिक्रियते। पूर्वापराधरोत्तरमेकदेशिनैकाधिकरणे इति सूत्रात् एकदेशिनैकाधिकरणे इति अनुवर्तते। एवञ्च द्वितीय तृतीय चतुर्थ तुर्याण्यन्यतरस्याम् इति सूत्रस्य अर्थः एतानि एकदेशिना सह प्राग्वद्वा। एतानि नाम द्वितीय तृतीय चतुर्थ तुर्य इति चत्वारः शब्दाः इति एते एकदेशिना सह प्राग्वद्वा, एकदेशिना अवयविना सह समस्यन्ते इति। उदाहरणं द्वितीयभिक्षा तृतीयभिक्षा चतुर्थभिक्षा तुर्यभिक्षा इति। तुर्य इत्युक्ते चतुर्थ इत्येव अर्थः। द्वितीयभिक्षा इत्यत्र वयं पश्यामः। द्वितीयभिक्षा इति उदाहरणं पश्यामः। द्वितीयं भिक्षायाः इति लौकिकविग्रहवाक्यं। द्वितीय सु भिक्षाङस् इति अलौकिकविग्रहवाक्यं। द्वितीय सु भिक्षाङस् इति स्थिते षष्ठी इति सूत्रेण अत्र षष्ठी तत्पुरुषसमासः प्राप्तः। षष्ठी तत्पुरुषसमासे प्राप्ते तदपवादतया द्वितीय तृतीय चतुर्थ तुर्याण्यन्यतरस्याम् इति सूत्रेण एकदेशे समासः। समासे सुपोधातुप्रातिपदिकयोः इति सुब्लुके द्वितीय भिक्षा इति जातम्। प्रथमानिर्दिष्टं समास उपसर्जनं प्रथमानिर्दिष्टं समास उपसर्जनं प्रथमानिर्दिष्टं समास उपसर्जनं समासविधायके शास्त्रे यत् प्रथमा विभक्त्यन्तेन निर्दिष्टं तदुपसर्जनसंज्ञं स्यात्। अत्र द्वितीय तृतीय चतुर्थ तुर्याण्यन्यतरस्याम् इति सूत्रे द्वितीय तृतीय चतुर्थ तुर्याणि इति प्रथमा विभक्त्यन्तेन निर्दिष्टम्, अतः तस्य उपसर्जनसंज्ञा। उपसर्जनसंज्ञायां द्वितीय इत्यस्य पूर्वनिपाते द्वितीयभिक्षा इति भवति। कृत्तद्धितसमासाश्च इत्यनेन प्रातिपदिकसंज्ञायां सुप्रत्यये द्वितीयभिक्षा सु तस्य भिक्षा इति स्त्रीलिङ्गे अस्ति इति कृत्वा हल्लिङ्गाभ्यो दीर्घासुतस्य पृक्तं हल् इत्यनेन सुलोपः द्वितीयभिक्षा। इदानीं द्वितीयं भिक्षायाः इति विग्रहे तत्पुरुषप्रकरणे उत्तरपदे
पदस्य यल्लिङ्गं वर्तते तदेव विशिष्टादपि भवति। प्रकृते उत्तरपदे भिक्षा इति स्त्रीलिङ्गे वर्तते, अतः द्वितीयभिक्षा इत्यत्रापि परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः द्वन्द्वे तत्पुरुषसमासे च परपदस्य यल्लिङ्गं तल्लिङ्गं विशिष्टात् भवति इति द्वितीयभिक्षा इति रूपं सिद्ध्यति। यदि अत्र षष्ठी तत्पुरुषः स्यात् तदानीं षष्ठी इति सूत्रेण अत्र षष्ठी तत्पुरुषसमासः वक्तव्यः। भिक्षाङस् इत्यस्य षष्ठी विभक्त्यन्तेन निर्देशात् अस्य उपसर्जनसंज्ञायां पूर्वनिपाते भिक्षा द्वितीया इति स्यात्। तन्मा भवतु इत्येतदर्थं तदपवादतया षष्ठी विभक्त्यपवादतया इदं सूत्रम् आरब्धम्। भिक्षायाः द्वितीयमर्धम् इत्यर्थः। भिक्षा इति वर्तते सम्पूर्णः एकः पदार्थः। भिक्षायाः द्वितीयमर्धं, द्वितीय अर्धं, प्रथमः न द्वितीयः, तत्र अर्धम् इति। एकदेशी भिक्षा इति एकदेशी, एकः महान् पदार्थः। एकदेशी इति पूर्वसूत्रादनुवर्तते। अतः द्वितीया इत्येतत् एकदेशिना भिक्षा इति एकदेशिना सुबन्तेन सह समस्यते। एवमेव तृतीयभिक्षा, चतुर्थभिक्षा, तुरीयभिक्षा इति ज्ञेयं स्वयं। तृतीयं भिक्षायाः, चतुर्थं भिक्षायाः, तुरीयं भिक्षायाः इति तत्र विग्रहवाक्यं। दलकृत्यम् एकदेशिना किम्? पुरापराधरोत्तरम् एकदेशिनैकाधिकरणे इति सूत्रात् एकदेशिना इति पदस्य अनुवृत्तिः मा भवतु इति प्रष्टुः आशयः। तदानीं सूत्रार्थः भवति एतानि प्राग्वद्वा, द्वितीय तृतीय चतुर्थ तुरीयाणि पदानि प्राग्वद्वा, एकदेशिना इति नास्ति। तदानीं नास्ति चेत् द्वितीयं भिक्षायाः भिक्षुकस्य इति वर्तते। अत्र द्वितीयं भिक्षायाः, पूर्वस्मिन् उदाहरणे द्वितीयं भिक्षायाः इत्यत्र एकदेशी आसीत्, भिक्षा इति एकदेशिनी आसीत्। इदानीं प्रकृते भिक्षायाः भिक्षुकस्य इति वर्तते। अत्र एकदेशी अवयवी नास्ति इति कृत्वा अत्र समासः न भवति। अत्र किञ्चित् विस्तृततया वयं पश्यामः। भिक्षायाः द्वितीयं भागं भिक्षुकस्य इत्यन्वयः। अत्र भिक्षा इति वर्तते, भिक्षायाः प्रथमभागः न। भिक्षाटनं कृत्वा सर्वम् आनीय स्थापितं, तत्र भागद्वयं कृतं, प्रथमः भागः द्वितीयः भागः। भिक्षायाः द्वितीयं भागं भिक्षुकस्य द्वितीयभागं प्रथमभागम् अन्यस्य इति अन्वयः। भिक्षायाः इति अवयवषष्ठी, भिक्षायाः इति अवयवषष्ठी द्वितीयम् इत्यत्र अन्वेति। भिक्षायाः इति अवयवषष्ठी द्वितीयम् इत्यत्र अन्वेति। द्वितीयम् इत्येतत् भिक्षुकस्य इत्यत्र अन्वेति, कर्मत्वेन अन्वेति। तत्र कर्तृकर्मणोः कृति इत्यनेन षष्ठी विभक्तिः प्राप्ता। द्वितीया भिक्षायाः द्वितीयायाः भिक्षुकस्य इति। किन्तु नलोकाव्यनिष्ठा क्लर्थतृणाम् इति कारकप्रकरणे एकं सूत्रमस्ति। तेन षष्ठी निषेधात् भिक्षायाः द्वितीयं भिक्षुकस्य इत्येव भवति। द्वितीयं भिक्षायाः भिक्षुकस्य, द्वितीयम् इत्येव, द्वितीयस्य भिक्षायाः भिक्षुकस्य इति न। अत्र द्वितीयम् इत्यस्य भिक्षुकस्य इत्यनेन समासः न भवति, द्वितीयं प्रति भिक्षुकस्य एकदेशित्वाभावात्। द्वितीयम् इत्यस्य प्रकृते द्वितीयम् इत्यस्य भिक्षुके अन्वयः न भवति। द्वितीयं भिक्षुकस्य नास्ति, अन्वयः न भवति। द्वितीयम् इत्यस्य भिक्षुकस्य इत्यनेन समासः न भवति। कुतः? भिक्षुकस्य एकदेशित्वाभावात्। द्वितीय इति शब्दः भिक्षुकस्य एकदेशी न, किन्तु भिक्षायाः एकदेशी वर्तते। अन्यतरस्यां ग्रहणसामर्थ्यात् पूर्णगुणसुहितार्थसदव्यतव्यसमानाधिकरणेन इति निषेधं बाधित्वा पक्षे षष्ठी समासः। प्रश्नः कः इत्युक्ते महाविभाषाधिकारे इदं सूत्रमस्ति। विभाषा, पूर्वम् उक्तं विभाषा इति सूत्रम् अत्र अधिक्रियते इति। एवं विभाषा इति सूत्रमत्र अधिक्रियते चेत् द्वितीय तृतीय चतुर्थ तुरीयाणि इत्येतावदेव सूत्रं कर्तव्यं, यतोहि विभाषा इति अनुवर्तते। एवं सिद्धे पुनः अत्र सूत्रे विभाषाबोधक अन्यतरस्यां ग्रहणं किमर्थम्?
अतः अन्यतरस्यां विभाषाबोधक अन्यतरस्यां ग्रहणसामर्थ्यात् पूर्णगुणसुहितार्थसदव्यतव्यसमानाधिकरणेन इति षष्ठी समासस्य यः निषेधः प्राप्तः सः निषेधः विकल्पेन भवति इति सूचनाय अन्यतरस्याम् इति पदं प्रयुक्तम्। एवञ्च भिक्षाद्वितीयम् इति रूपमपि भवति। द्वितीयं भिक्षायाः इत्यत्र इदानीम् एकदेशीय समासः विकल्पेन एकदेशीय समासः न भवति चेत् षष्ठी इति सूत्रेण अत्र पश्यतु द्वितीयं भिक्षायाः इति लौकिकविग्रहवाक्यं द्वितीयासु भिक्षाङ्गस् इति अलौकिकविग्रहवाक्यं अत्र द्वितीय तृतीय इति समासः न भवति इति पक्षे विकल्पेन भवति न भवति इति पक्षे षष्ठी इति सूत्रेण समासे तत्र षष्ठी इति समासविधायकं शास्त्रं तद्बोधकं वाक्यं भिक्षायाः इति अतः तस्य उपसर्जनसंज्ञायाम् उपसर्जनपूर्वमित्यनेन पूर्वनिपाते भिक्षाद्वितीया इति जातं। भिक्षाद्वितीया इदानीं परवल्लिङ्गं द्वन्द्व तत्पुरुषयोः इति परपदस्य प्रकृते द्वितीया इति नपुंसकलिङ्गे वर्तते अतः विशिष्टादपि नपुंसकलिङ्गेव प्रयोगः भवति भिक्षाद्वितीयम् इति। अग्रे प्राप्तापन्ने च द्वितीयया इति सूत्रं। प्राप्तापन्ने च द्वितीयया इति पदच्छेदः त्रिपदं सूत्रं। प्राप्तापन्ने इति प्राप्तापन्ना इति शब्दस्य प्रथमा विभक्ति द्विवचनं च इति अव्ययम्। द्वितीयया इति द्वितीया इति शब्दस्य तृतीया विभक्ति एकवचनम्। अत्र विग्रहः प्राप्ता च आपन्ना च प्राप्तापन्ने इति। चार्थे द्वन्द्वः इति सूत्रेण इतरेतरयोगद्वन्द्वः समासः। विभाषा इति सूत्रम् अत्र अनुवर्तते। तत्पुरुषः इति अधिक्रियते समर्थः पदविधिः इति अधिक्रियते। द्वितीय तृतीय चतुर्थ तुर्याण्यन्यतरस्याम् इति सूत्रात् अन्यतरस्याम् अत्र किञ्चित् दोषः वर्तते अन्यतरस्याम् इति च अनुवर्तते। एवञ्च प्राप्तापन्ने च द्वितीयया इति सूत्रस्य अर्थः प्राप्त आपन्न एतौ शब्दौ द्वितीयान्तेन समस्येते द्वितीया विभक्त्यन्तेन समस्येते तयोः अकारः अन्तादेशत्वेन विधीयते। तयोः प्राप्त आपन्न इति यः आकारः वर्तते तस्य आकारस्य अकारः अन्तादेशत्वेन विधीयते। तदग्रे पश्यामः वयम्। अत्र चकारः द्वितीया समास समुच्चयार्थः प्राप्तापन्ने च इति वर्तते। चकारः द्वितीया समासः भवति इति बोधयति। अन्यतरस्याम् इति अनुवर्तते एव। उदाहरणं प्राप्तजीविका आपन्नजीविका इति। प्राप्तजीविकः इत्यत्र प्राप्तजीविका आपन्नजीविका प्राप्तजीविकः आपन्नजीविकः इति भवेत्। तत् प्राप्तजीविकः आपन्नजीविकः इति। प्राप्तजीविकः इत्यत्र प्राप्तः जीविकाम् इति लौकिकविग्रहवाक्यं प्राप्तासु जीविका अम् इति अलौकिकविग्रहवाक्यं प्राप्तासु जीविका अम् इति स्थिते प्राप्तापन्ने च द्वितीयया एतत् राप्तापन्ने च जातं प्राप्तापन्ने च द्वितीयया इति सूत्रेण समासः। सुपोधातु प्रातिपदिकयोः इत्यनेन सुब्लुक प्राप्तजीविका इति जातम्। इदानीं प्राप्तापन्ने च द्वितीयया इति सूत्रे प्राप्त आपन्न इति प्रथमा विभक्ति द्विवचनमिति उक्तं। समासविधायकं शास्त्रं प्राप्तापन्ने च द्वितीयया इति शास्त्रं तत्र प्रथमा विभक्त्यन्तेन निर्दिष्टं प्राप्त इति अतः तस्य उपसर्जनसंज्ञायां पूर्वनिपातः प्राप्तजीविका इति। इदानीं प्राप्तजीविका इति स्थिते एकविभक्ति च पूर्वनिपाते विग्रहे अन्यतविभक्तिकं तदुपसर्जनसंज्ञं स्यात् न तु तस्य पूर्वनिपातः। प्राप्तः जीविकां प्राप्तां जीविकां प्राप्तेन जीविकां प्राप्ताय जीविकां प्राप्तात् जीविकाम् इति इत्यत्र जीविका इति नियतविभक्तिकमस्ति। अतः तस्य उपसर्जनसंज्ञायां गोस्त्र्योरुपसर्जनस्य इत्यनेन ह्रस्वः प्राप्तजीविका इति जातं। कृत्तद्धितसमासाश्च प्रथमा विभक्ति एकवचनविवक्षायां सु वृत्ते विसर्गे प्राप्तजीविकः एवमेव आपन्नजीविकः इत्यपि द्रष्टव्यम्। जीविका प्राप्तः इत्यत्र प्राप्तः जीविकाम् इति लौकिकविग्रहवाक्यं प्राप्तासु जीविका अम् इति अलौकिकविग्रहवाक्यम्। इदानीं प्राप्तापन्ने च द्वितीयया इति सूत्रेण विकल्पेन एकदेशीयसमासः इति उक्तम्। अन्यतरस्याम् इति अनुवर्तते। अतः
तेन सूत्रेण एकदेशीयसमासः न भवति चेत् द्वितीयाश्रितातीतपतितगतात्यस्तप्राप्तापन्नैः द्वितीयान्तं प्राप्त श्रित अतीत पतित गत अत्यस्त प्राप्त आपन्न इत्येतैः सह समस्यते इति। अतः समासे इदानीं सुपोधातु इति सुब्लुकि तत्र जीविका शब्दस्य प्रथमा विभक्त्यन्तेन निर्देशात् जीविका प्राप्ता प्राप्त इति जातम्। इदानीं कृत्तद्धितसमासश्चेति प्रातिपदिकसंज्ञायां प्रथमा विभक्ति एकवचनविवक्षायां औजस् इत्यादि सूत्रेण सुप्रत्यये ऋत्वे विसर्गे च जीविका प्राप्तः इति। एवमेव जीविकापन्नः इत्यत्रापि द्रष्टव्यम्। जीविका आपन्नः जीविकाम् इति, आपन्नः जीविकां जीविकापन्नः इति भवति। अत्र सूत्रे द्वितीयया अ इति छित्त्वा अकारोऽपि विधीयते। मया पूर्वमुक्तम् अत्र सूत्रार्थवर्णने प्राप्त आपन्न एतौ शब्दौ द्वितीयान्तेन समस्येते तयोः अकारः अन्तादेशत्वेन विधीयते इति। इति चित्वा अकारोऽपि विधीयते। तेन जीविकां प्राप्ता स्त्री प्राप्तजीविका, जीविकां प्राप्ता स्त्री प्राप्तजीविका इत्यत्र एवं पश्यतु। प्राप्ता सुजीविका अम्म, इदानीं प्राप्ता जीविका, अन्यत् सर्वं समानं, प्राप्ता जीविका इति जातं। प्राप्ता इत्यत्र आकारस्य अकारः द्वितीयया इति वर्तते। पश्यतु अत्र प्राप्त आपन्न एतौ शब्दौ द्वितीयान्तेन प्राप्ता जीविकामिति द्वितीयान्तमस्ति। तत्र प्राप्ता इति अकारः अन्तादेशत्वेन भवति। स्त्रीलिङ्गे आकारस्य अकारादेशः भवति। भवति चेत् प्राप्तजीविका इति जातम्। एवञ्च किं भवति? जीविकां प्राप्ता स्त्री प्राप्तजीविका, आपन्नजीविका, अत्रापि तथैव जीविकाम् आपन्ना स्त्री सा आपन्नजीविका। अग्रे कालाः परिमाणिना, कालाः परिमाणिना इति पदच्छेदः द्विपदं सूत्रम्। कालाः इति कालशब्दस्य प्रथमा विभक्ति बहुवचनं, परिमाणिना इति परिमाणिन् इति शब्दस्य तृतीया विभक्ति एकवचनं। कालाः इति प्रथमा विभक्ति बहुवचनं। परिमाणम् अस्य अस्ति इति परिमाणी, तेन परिमाणिना। परिमाणं नाम ज्ञायते। परिमाणं विभाषा इति सूत्रमनुवर्तते। तत्पुरुषः इति समर्थः पदविधिः इति च सूत्रमनुवर्तते। एवञ्च परिच्छेद्यवाचिना, अत्र पकारः गतः, परिच्छेद्यवाचिना सुबन्तेन सह कालाः समस्यन्ते। परिच्छेद्यवाचिना सुबन्तेन सह कालाः समस्यन्ते। मासजातः इति उदाहरणे पश्यतु। मासजातः इत्यत्र मासः जातस्य यस्य सः इति लौकिकविग्रहवाक्यं, माससुजाताङस् इति अलौकिकविग्रहवाक्यं। माससुजाताङस् इति स्थिते कालाः परिमाणिना। परिच्छेद्यवाचिना सुबन्तेन सह कालवाचकं सुबन्तं समस्यते। परिच्छेद्यवाचकं सुबन्तम् अत्र मास इति, परिच्छेद्यवाचकं सुबन्तम् अत्र जात इति। परिच्छेद्यवाचिना सुबन्तेन सह कालाः समस्यन्ते। परिच्छेद्यवाचकम् अत्र जातस्य इति, कालवाचकं मास इति। सप्ताहः, मासः, वर्षम् एतत् सर्वं कालवाचिपदम्। अतः किं भवति? परिच्छेद्यवाचिना जात इति शब्देन कालवाचकं सुबन्तं समस्यते चेत् कालः परिमाणिना इति समासः सुब्लुकि मासजात इति जातम्, उपसर्जनसंज्ञा, पूर्वनिपातः, प्रातिपदिकसंज्ञा, प्रथमा विभक्ति एकवचने सु, मासजातः। परवल्लिङ्गं द्वन्द्व तत्पुरुषयोः, द्वन्द्वे तत्पुरुषे च अयं तत्पुरुषः परपदस्य लिङ्गं तद्विशिष्टात् भवति। जातः इति पुल्लिङ्गे अस्ति, अतः मासजातः इत्यपि पुल्लिङ्गे भवति। गृहकार्यं द्वितीय-तृतीय सूत्रं पूरयेत। द्वितीयः प्रश्नः प्राप्तापन्ने च द्वितीयया सूत्रं यथा ग्रन्थं व्याख्यात। तृतीयः प्रश्नः कालाः परिमाणिना इति सूत्रस्य उदाहरणं किम्? मुनित्रयं नमस्कृत्य तदुक्तेः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं रच्यते।